ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच वरीयानेष ते प्रश्नः कृतो लोकहितं नृप। आत्मवित्सम्मतः पुंसां श्रोतव्यादिषु यः परः। श्रोतव्यादीनि राजेन्द्रनृणां सन्ति सहस्रशः। अपश्यतामात्मतत्त्वं गृहेषु गृहमेधिनाम्। निद्रया ह्रियते नक्तं व्यवाजेन च वावयः। दिवाचार्थे हया राजन् कुटुम्बभरणेन वा। देहापत्यकलत्रादिष्वात्मसैन्येष्वसत्स्वपि तेषां प्रमत्तो निधनं पश्यन्नपि न पश्यति। तस्माद्भारत सर्वात्मा भगवानीश्वरो हरिः। श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यश्चेच्छता भयम्। एतावान् साङ्ख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसामन्ते नारायणस्मृतिः। प्रायेण मुनयो राजन्निवृत्ता विधिषेधतः। नैर्गुण्यस्थारमन्ते स्म गुणानुकथने हरेः। इदं भागवतं नाम पुराणं ब्रह्मसंहितम्। अधीतवान् द्वापरादौ पितुर्द्वैपायनादहम्। परिनिष्ठितोऽपि नैर्गुण्य उत्तमश्लोकलीलया। गृहीतचेता राजर्षेयाख्यानं यदधीतवान् तदहन्तेऽभिधास्यामि महापौरुषिको भवान्। यस्य श्रद्दधतामाशु स्यान्मुकुन्दे मतिः सति। एतन्निर्विद्यमानानामिच्छतामकुतो भयम्। योगिनां नृपनिर्णीतं हरेर्नामानुकीर्तनं। किं प्रमत्तस्य बहुभिः परोक्षैर्हायनैरिह। वरं मुहूर्तं विदितं घटेत श्रेयसे यतः। खट्वाङ्गो नाम राजर्षिर्ज्ञात्वेयत्तामिहाजुषः। मुहूर्तात् सर्वमुत्सृज्य गतवान् भयं हरिम्। तवाप्येतर्हि कौरव्यसप्ताहं जीवितावधिः। उपकल्पय तत्सर्वं तावद्यत्साम्परायिकम्। अन्तकाले तु पुरुषागते गतसाध्वसः। छिन्द्यादसङ्गशस्त्रेण स्पृहान् देहे नुये च तम्। गृहात् प्रव्रजितो धीरः पुण्यतीर्थजलाप्लुतः। शुचौ विविक्त आसीनो विधिवत्कल्पितासने। अभ्यसेन्मनसा शुद्धं त्रिवृद्ब्रह्माक्षरं परम्। मनो यच्छेज्जितश्वासो ब्रह्मबीजमपि स्मरन्। नियच्छेद्विषयेभ्योक्षान्मनसा बुद्धिसारथिः। मनः कर्मभिराक्षिप्तं शुभार्थे धारयेद्धियां। तत्रैकावयवं ध्यायेदव्युच्छिन्नेन चेतसा। मनो निर्विषयं युक्त्वा ततः किञ्चन न स्मरेत्। पदं तत्परमं विष्णोर्मनो यत्र प्रसीदति। रजस्तमोऽभ्यामाक्षिप्तं विमूढं मन आत्मनः। यच्छेद्धारणया धीरो हन्ति या तत्कृतं मलम्। यस्यां सन्धार्यमाणायां योगिनो भक्तिलक्षणः। आशु सम्पद्यते योग आश्रयं भद्रमीक्षतः। राजोवाच यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता। यादृशी वा हरेदाशु पुरुषस्य मनोमलम्। श्रीशुक उवाच जितासनो जितश्वासो जितसङ्गो जितेन्द्रियः। स्थूले भगवतो रूपे मनः सन्धारयेद्धिया। विशेषस्तस्य देहोऽयं स्थविष्ठश्च स्थवीयसा। यत्रेदं दृश्यते विश्वं भूतं भव्यं भवच्च सत्। आण्डकोशे शरीरेऽस्मिन् सप्तावरणसंयुते। वैराजः पुरुषो योऽसौ भगवान् धारणाश्रयः। पातालमेतस्य हि पादमूलं पठन्ति पार्ष्णिप्रपदे रसातलम्। महातलं विश्वसृजोऽथ गुल्फौ तलातलं वै पुरुषस्य जङ्घे। द्वे जानुनी सुतलं विश्वमूर्तेरुरुद्वयं वितलं चातलं च। महीतलं तज्जघनं महीपतेन भस्तलं नाभिसरो गृह्णन्ति।
उरस्थलं ज्योतिरनेकमस्य ग्रीवामहर्वदनं वैजनोऽस्य तपोरराटीं विदुरादिपुंसः सत्यन्तु शीर्षाणि सहस्रशीर्ष्णः इन्द्रादयो बाहव आहुरुस्राः कर्णोदिशः श्रोत्रममुष्य शब्दः नासत्यदस्रौ परमस्य नासे घ्राणोऽस्य गन्धो मुखमग्निरिद्धः द्यौरक्षिणी चक्षुरभूत्पतङ्गः पक्ष्माणि विष्णोरहनीबुभे च तद्भ्रू विजृम्भः परमेष्टिधिष्ण्यमापोऽस्य तालो रसजेव जिह्वा छन्दांस्यनन्तस्य शिरो गृह्णन्ति दंष्ट्रायमस्नेहकलाद्विजानि हासो जनोन्मादकरी च माया दुरन्तसर्गो यदपाङ्गमोक्षः व्रीडोत्तरोष्ठोधर एव लोभो धर्मस्तनो धर्मपथोऽस्य पृष्ठम् कस्तस्य मेढ्रं वृषणौ च मित्रो कुक्षिः समुद्रा गिरयोऽस्थिसङ्घाः नद्योऽस्य नाड्योऽथ तनूरुहाणि महीरुहा विश्वतनोर्नृपेन्द्र अनन्तवीर्यश्वसितं मातरिश्वा गतिर्वयः कर्मगुणप्रवाहः ईशस्य केशान् विदुरम्बुवाहान् वासस्तु सन्ध्यां कुरु वर्यभूम्नः अव्यक्तमाहुर्हृदयं मनश्च स चन्द्रमाः सर्वविकारकोशः विज्ञानशक्तिं महिमामनन्ति सर्वात्मनोऽन्तःकरणं गिरित्रम् अश्वाश्वतर्युष्ट्रगजानखानि सर्वे मृगाः पशवः श्रोणिदेशे वयांसि तद्व्याकरणं विचित्रं मनुर्मनीषा मनुजो निवासः गन्धर्वविद्याधरचारणाप्सरस्वरस्मृतिरसुरानीकवीर्यः ब्रह्माननं क्षत्रभुजो महात्मा विडूरुरङ्घ्रिश्रितकृष्णवर्णः नानाभिधाभीज्यगणोपपन्नो द्रव्यात्मकः कर्मवितानयोगः इयानसावीश्वरविग्रहस्य जस्सन्निवेशः कथितो मया ते सन्धार्यतेऽस्मिन् वपुषि स्थपिष्ठे मनस्वबुद्ध्या नयतोऽस्ति किञ्चित् स सर्वधीवृत्यनुभूत सर्व आत्मा यथा स्वप्नजनेक्षितैकः तं सत्यमानन्दनिधिं भजेत नान्यत्र सज्जेद्यत आत्मपातः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे महापुरुषसंस्थानुवर्णने प्रथमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।